श्रीविष्णवे च विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् दशकं नाल अष्टाङ्गयोगौ तत्सिद्धिप्रकारौ कल्यतां मम कुरुष्वतावतीं कल्यते भवतु वासनं यया स्पष्टमष्टविधयोगचर्यया पुष्टयाशु तव तुष्टिमाप्नुया ब्रह्मचर्यदृढदादिभिर्यमैराप्लवादिनियमैश्च पाविदा कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्दरनुचिन्त्यसन्ददं प्राणवायुमभियम्यर्मला इन्द्रियाणि विषया दधा महत्या स्महे भवदुपासनो अस्फुटे वपुषिते प्रयत्नतो ते भक्तिरसमन्दराद्रतामुद्वहेम भवदं घृचिन्दता विस्फुडावयवभेदसुन्दरं त्वद्वभुः सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरदा ध्यायतां सकलमूर्तिमीदृशीमुन्मिषन्मधुरदाहृदात्मनां सान्द्रमोदरसरूपमान्दरं ब्रह्मरूपमयि भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिता पुनरदपरिच्छुदावारभेमहि च धारणादिगम् इत्थमभ्यसननिर्भरोलसत्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिदां गदा सञ्जरेम शुकनारदादिवत् त्वत्समाधिविजये तु यः मोक्षरसिग क्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नय त्यज सुषुन्नया लिङ्गदेहमपि सन्ध्यजन्नधो लीयते त्वयि परिनिराग्रहऊर्ध्वलोककुतुकी तु मूर्धदः सार्धमेव करणैर्निरीयते अग्निवासरवणर्षपक्षगैरुत्तरायणजुषा च दैवतैः दै। प्रापितो रविपदं भवत्परो मोदवान्ध्रुवपदान्दमीयते आस्ति महरालये यदा शेषवक्त्रदहनोष्मणाद्यते ईयते भवदुपाश्रयस्तदा मेधसप तत्र वा तव पदेधवावसन् प्राकृतप्रलय एदि स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य च क्षिदिपयो महो निलद्यो महत्प्रकृतिसप्तकावृतिः तत्तदात्मगदया विशं सुखी यादि ते पदमनावृतं विभो अर्चिरादिगतिमीदृशीं व्रजन् विच्युदिं न भजते जगत्पदे प्रचिदात्मगभवद्गुणोदयानुच्चरन्दमहिलेश पाहिमा